அனைவரையும் ஆன்மீகம் ஆனந்தம் சேனலுக்கு அன்போடு வரவேற்கிறேன் விநாயகரை போற்றி துதிக்கக்கூடிய கணேஷா அஷ்டோத்தர சதநாமாவளியை இந்த பதிவில் நாம் பார்க்கலாம் ஓம் ஸ்ரீ குருப்யோ நமஹ ओम गजाननाय नमः, ओम गणाध्यक्षाय नमः, ओम विघ्नराजाय नमः, ओम विनायकाय नमः, ओम द्वैमातुराय नमः, ओम सुमुखा नमः, ओम प्रमुखाय नमः, ओम सन्मुखा नमः, ओम कृतिने नमः, ओम ज्ञानादीपाय नमः, ओम सुख नमः, ओम सुराध्यक्षाय नमः ॐ सुरारिभिदे नमः ॐ महागणपतये नमः ॐ मान्याय नमः ॐ महन्मान्याय नमः ॐ मृडात्मजाय नमः ॐ पुराणाय नमः ॐ पुरुषाय नमः ॐ पोष्णे नमः ॐ पुष्करिणे नमः ॐ पुण्यकृते नमः ॐ अग्रगण्याय नमः ॐ अग्रपूज्याय नमः ॐ अग्रगामिने नमः ॐ मन्त्रकृते नमः ॐ चामिक्करप्रभाय नमः ॐ सर्वस्मै नमः ॐ सर्वोपास्याय नमः ॐ सद्वकर्त्रे नमः ॐ सर्वनेत्रे नमः ॐ सर्वसिद्धिप्रदाय नमः ॐ सर्वसिद्धाय नमः ॐ सर्ववन्द्याय नमः ॐ महाकालाय नमः ॐ महाबलाय नमः ॐ हेरम्बाय नमः ॐ लम्बजटराय नमः ॐ ह्रस्वग्रीवाय नमः ॐ महोदराय नमः ॐ मदोत्कटाय नमः ॐ महावीराय नमः ॐ मन्त्रिणे नमः ॐ मङ्गलदाय नमः ॐ प्रथमाचार्याय नमः ॐ प्रज्ञाय नमः ॐ प्रमोदाय नमः ॐ मोदकप्रियाय नमः ॐ धृतिमते नमः ॐ मतिमते नमः ॐ कामिने नमः ओं कपितपनसप्रियाय नमः ओम ब्रह्मचारिणे नमः ओम ब्रह्मविदे नमः ओम ब्रह्मवंदिताय नमः ओम नम नमः ओम विष्णुप्रियाय नमः ओम भक्तजीविताय नमः ओम जितमंन्मथा नमः ओम ऐश्वर्यदाय नमः ओम गृहध्यायसे नमः ओम सिद्धसेविताय नमः ओम विघ्नकर्ये नमः ॐ विघ्नहर्त्रे नमः ॐ विश्वनेत्रे नमः ॐ विराजे नमः ॐ स्वराजे नमः ॐ श्रीपतये नमः ॐ वाक्पतये नमः ॐ श्रीमते नमः ॐ शृङ्गिणे नमः ॐ श्र नमः ॐ शिप्रियाय नमः ॐ शीघ्रकारिणे नमः ॐ शाश्वताय नमः ॐ शिवनन्दनाय नमः ॐ बलोद्धदाय नमः ॐ भक्तनिदये नमः ॐ भावगम्याय नमः ॐ भवात्मजाय नमः ॐ महते नमः ॐ मङ्गलदायिने नमः ॐ महेशाय नमः ॐ महिताय नमः ॐ सत्यधर्मिणे नमः ॐ सदाधाराय नमः ॐ सत्याय नमः ॐ सत्यपराक्रमाय नमः ॐ शुभाङ्गाय नमः ॐ शुप्रदन्दाय नमः ॐ शुभदाय नमः ॐ शुभविग्रहाय नमः ॐ पञ्चपातकनाशिनी नमः ॐ पार्वतीप्रियनन्दनाय नमः ॐ विश्वेशाय नमः ॐ विबुधाराध्यपदाय नमः ॐ वीरवराग्रहाय नमः ॐ कुमारगुरुवन्द्याय नमः ॐ कुञ्जरासुरभञ्जनाय नमः ओं वल्लभाय नम ओं वराभयकंबुज नमः ओम सुधाकलशहस्ताय नमः ओम सुधाकधराय नमः ओम पंचहस्ताय नमः ओम प्रधानेशाय नमः ओम पुरातनाय नम ओं नमः इति श्री गणेशाष्टोत्तर शतनामावली संपूर्णम् இது போன்ற ஆன்மீக விஷயங்களுக்கு மறக்காமல் நம்ம சேனலை சப்ஸ்கிரைப் பண்ணிக்கோங்க நல்லதே நடக்கட்டும் நன்மையை பிறக்கட்டும் நன்றி வணக்கம்